नमस्कारम् श्रीमत् भगवत गीता अध्यायम् अंच कर्म संन्यास योगम् अर्जुन उवाच संन्यासं कर्मणां कृष्णा पुनर्योगं च शंससि यत् श्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम् श्री भगवानुवाच संन्यास कर्मयोगच्च निःश्रेयः सकरावुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते ज्ञेयस नित्यसंन्यासी यो न द्वेष्टि न कांक्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते सांख्ययोगौ पृथक् बाला प्रवदन्दीन पण्डिता एकमप्यास्तिदः सम्यक् उभयोर्विन्दते फलम् यत् साङ्ख्यै प्राप्यते स्थानम् तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रिया सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येद तत्त्ववि पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याध्याय कर्माणि सङ्गं त्यक्त्वा करोति य लिप्यते न स पापेन पद्मपत्रमिमाम्भस कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिना कर्म कुर्वन्ति सङ्गं तुक्त्वात्मशुद्धये युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तकामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभु न कर्म फलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभु अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तव ज्ञानेन तु तदज्ञानं
तेषां नाशितमात्मनः तेषामादित्यवज्ञानम् प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणः गच्छन्ते पुनरावृत्ति ज्ञाननिर्धूतकल्मषा विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनी शुनि चैवश्वपाके च पंडिता समदर्शिनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितन्मनः निर्दोषं हि समं ब्रह्मा तस्माद् ब्रह्मणि ते स्थिता न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रिया स्थिरबुद्धिरसम्मूढो ब्रह्मविद्ब्रह्मणि स्थितः बाह्यस्पर्शे स्वसक्तात्मा विन्दत्यात्मनि यत्सुखम् स ब्रह्मयोगयुक्तात्मा सुखमक्षय्यमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्दवन्दकौन्देया न तेषु रमते बुधः शक्नोति हैव सुचोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्धसुगोऽन्धरारामास्तदान्धर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणम् ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणम् ऋषयक्षीणकल्मषा छिन्नद्वैतायदात्माना सर्वभूतहितेरता कामक्रोधवियुक्तानां यदीनां यतचेतसाम् अभीदो ब्रह्मनिर्वाणम् वर्तते विदिहात्मना स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुस्थैवान्तरे भ्रुवो प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यदीन्द्रियमनो बुद्धिर्मुनिर्मोक्षपरायणः विगदेच्छाभयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसा सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं पृच्छति।